पितरो भवन्ति मानो मध्यारेरिखितायुरगन्तौ अदितिर्द्यौरदतिरन्तरिक्षमदतिर्माता स पिता स पुत्रः विश्वे देवा यदति पञ्चजना अदितिर्जातमदतिर्जनितवं दीर्घायुताय बलाय वरजसे सुप्रजात्वाय सहसा अथो जीव शरदः शतम्। फूल अपने बाएं हाथ पर रखा, अपने बाएं हाथ पे दाहिने हाथ से दूध दूध दाना अक्षत कलश में छोड़ा। फूल और अक्षत। हाँ, इस अक्षत फूल दोनों मिला छोड़ा। ओम देवो शांति, अंतरिक्ष शांति, पृथ्वी शांति, रापः शांति, रोखदया शांतिर, वनस्पतयः शांतिर, विश्वे देवाः शांति, ब्रह्म शांति, सर्वज्ञं शांति, शांतिरेव शांति, सामा शांतिरेधिः। यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भव सर्वारिष्टे सुशान्तिर्भवतु। हाथ से पृथ्वी का स्पर्श करें। ओम भूरस भूमिरस दितिरस विश्वधा विश्वस्य भुवनस धत्रिय पृथ्वी यक्ष पृथ्वी द्रहु पृथ्वी माहिंसिः। ततो नमस्कारं करोमि। नमस्कार। भगवान गणेश जी का स्मरण करें। ओम हरि ओम सुमुखस्य एकदन्तस्य कपिलो गजकर्णो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि पठे शृणुयाद्यपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सङ्कटेश्चैवाविघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवरणं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्ते अभीष्टासिद्ध्यर्थं पूजितो यासुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनोहरिः। तदेव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपतेस्ते भृगुंस्रां लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः। येषामिन्देवरस्य हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवादेतिर्मतिर्मम्। अनन्या चिन्तयन्तो मायजना पायुपास्ते तेषां नित्यभियुक्तानां योगक्षेमं वहाम्यम्। अस्मृतेश कलकल्याणं भाजनं यत्र जायते पुरुषं तं यं नित्यं व्रजां शरणं हरिं। सर्वेषारम्भकार्येषु त्रयस्त्रिभुवनेश्वराः देवातिसिद्धिना सिद्धिं ब्रह्मौ साञ्जनार्दनाः। विश्वेशं माधवं ढुड्ढिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानीं मणिकर्णिकां। वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्मा विष्णुमहेश्वरान् सरस्वती प्रणम्यादौ सर्वकार्यार्थसिद्धये श्रीमन्महागणाधिपतये नमः। काल लेने की दुई जाए गायब है का ओम हरि ओं नमः परमात्मने श्री पुराण पुरुषोत्तमाय अद्य ब्राह्मणो हंसि प्रारब्धे श्री श्वेतवाराहो कल्पे वैवस्वनन्तरे अष्टाविंशतितमे युगे कलयुगे कल्पितं शरणे जम्बूद्वीपभूर्लोके भरतखण्डे आर्यावर्तैकदेशे कुण्डप्रदेशे उत्तरप्रदेशे स्थित सुल्तानपुर जनपदान्तर्गत श्रीपुर ग्रामे मासनां मासोत्तमे मासे पौषमासे शुभे कृष्णपक्षे कृष्णायाम् अमावस्यां तिथौ चंद्रवार वासं ओमद्य कश्यप गोत्रोत्पन्नोऽहम् अजय कुमार वर्मणः कृतैतत् भूमिपूजन निमित्त्यर्थकं गणेशम्बिका पूजनं कलशस्थापनं ब्राह्मणद्वारा स्वस्तिवाचनं तदङ्गत्वेन शिलापूजनं च अहं करिष्ये। ॐ जजाग्रतो दोरमुदैतदेवं तदसुप्तस्तथैवैतदोरङ्गमं ज्योतिखां ज्योतिरेकं। तन्मे मनः शिव संकल्पमस्तु, संकल्प सिद्धिरस्तु, संकल्प वृद्धिरस्तु, संकल्प कुशलमस्तु। कलश पकड़ा ओ माझे ग्रम कलशम पकड़े ना खाली बस। ओ माझे ग्रम कलशम महिया तो विसंतदा पूर्ण छोड़ धारा पैस्ती पूर्ण मा विस्त्राद्रैः। छोड़ दो कलश में जल, जल कहाँ बोले रहे हाँ, पूरा खाई लो तब क्यों कह रहे हैं।